कृष्णयजुर्वेदे क्रमपाठे सप्तमकाण्डे चतुर्थः प्रश्नः प्रारम्भः। ओम् बृहस्पतिरकामयत अकामयतश्रुत शृणुमे मे देवाः देवादधीरन् अधीरम् गच्छेयम् गच्छेयम् पुरोधा पुरोधामिति पुरोधामिति पुरोधा इति सः स एतम् एतम् चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमपश्यत् चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् अपश्यत्तम् तमा आहरत् अहरत्तेन तेनायजत अयजत ततः अतो वै वै तस्मै तस्मै श्रुत् श्रद्देवाः देवा अदधत अदधतागच्छत् अगच्छत् पुरोधाम् पुरोधान्ये पुरोधामिति पुरहाधाम् एवम् एवम् विद्वागुंसः विद्वागुंसश्चतुर्विंशतिरात्रम् चतुर्विंशतिरात्रमासते चतुर्विंशतिरात्रमिति चतुर्विंशतिरात्रम् आसते श्रुत् श्रुतेभ्यः एभ्यो मनुष्याः मनुष्यादधते दधते गच्छन्ति गच्छन्ति पुरोधाम् पुरोधाम् ज्योतिः पुरोधामिति पुरहाधाम् ज्योतिर्गौः गौरायुः आयुर्हि इति त्र्यहाः त्र्यः भवन्ति त्र्यः इति त्र्यहाः भवन्तीयम् इयम् वाव वावज्योतिः ज्योतिरन्तरिक्षम् अन्तरिक्षम् गौः गौरसौ असा वायुः आयुरिमान् इमानेव एव लोकान् लोकानभ्यारोहन्ति अभ्यारोहन्त्यपि पूर्वम् अभ्यारोहन्त्येत्यभि आरोहन्ति अभिपूर्वम् त्र्यहाः अभिपूर्वमित्यभि पूर्वम् त्र्यहा भवन्ति त्र्यः इति त्र्यहाः भवन्त्यभिपूर्वम् अभिपूर्वमेव अभिपूर्वमित्यभि पूर्वम् एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहायम् लोकमभ्यारोहन्ति अभ्यारोहन्ति सत्रम् अभ्यारोहन्त्येत्यभि आरोहन्ति असत्रम् वै वा एतत् एतद्यत् यदछन्दोमम् यछन्दोमम् यत् यछन्दोममित्य छन्दहामम् यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दहामाः भवन्ति तेन तेन सत्रम् सत्रम् देवताः देवता एव पृष्ठैः पृष्ठैरव अवरुन्धते रुन्धते पशून् पशून् छन्दोमैः छन्दोमैरोजः छन्दोमैरिति छन्दहामैः ओजो वै वै वीर्यम् वीर्यम् पृष्ठानि पृष्ठानि पशवः पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दहामाः ओजस्येव एव वीर्ये वीर्ये पशुषु पशुषु प्रति प्रतिष्ठन्ति तिष्ठन्ति बृहद्रसुन्दराभ्याम् बृहद्रसुन्दराभ्याम् यन्ति बृहद्रसुन्दराभ्यामिति बृहद्रसुन्दराभ्याम् यन्तीयम् इयम् वाव वावरसुन्दरम् रथन्दरमसौ रथन्दरमिति रसम् रथम् असौ बृहद् बृहदाभ्याम् आभ्यामेव एव यन्ति यन्त्यसोः रथो अनयोः रथो यद्यसोः अनयोरेव एव प्रति प्रतिष्ठन्ति तिष्ठन्त्येते एते वै एते इत्येते वै यज्ञस्य यज्ञस्या अञ्जसायनी अञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसायनी श्रुति ताभ्याम् श्रुति इति श्रुति ताभ्यामेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकञ्यन्ति यन्ति चतुर्विंशतिरात्रः चतुर्विंशतिरात्रो भवति चतुर्विंशतिरात्र इति चतुर्विंशतिरात्रः भवति चतुर्विंशतिः चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः संवत्सरः संवत्सर इति संवत्सरः संवत्सरः सुवर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुवहागः लोकः संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुवहागे लोके प्रति प्रतिष्ठन्ति तिष्ठन्त्यथो अथो चतुर्विंशत्यक्षरा अथो इत्यथो चतुर्विंशत्यक्षरा गायत्री चतुर्विंशत्यक्षरे चतुर्विंशति अक्षरः गायत्री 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 ब्रह्मवर्चसम् ब्रह्मवर्चसम् गायत्र्या ब्रह्मवर्चसमिति ब्रह्मवर्चसम् गायत्र्यैव एव ब्रह्मवर्चसम् ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवरुन्धते रुन्धतेति रात्रौ अतिरात्रावभितः अतिरात्रा इत्यति रात्रौ अभितो भवतः भवतो ब्रह्मवर्चसस्य ब्रह्मवर्चसस्य परिगृहीत्यै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य परिगृहीत्या इति परिगृहीत्यै यथा वै वै मनुष्याः मनुष्या एवम् एवम् देवाः देवाग्रे अग्र आसन् आसन्ते ते कामयन्त कामयन्तावर्द्यम् अवर्द्यम् पाप्मानम् पाप्मानम् मृत्युम् मृत्युमपहत्य अपहत्य दैवीम् अपहत्येत्यपहत्य
दैवीकम् सकुंसदम् सकुंसदम् गच्छेम सकुंसदमिति संसदम् गच्छेमेति इति ते तदेतम् एतम् चतुर्विपुंशतिरात्रम् चतुर्विपुंशतिरात्रमपश्यन् चतुर्विपुंशतिरात्रमिति चतुर्विपुंशतिरात्रम् अपश्यन्तम् तमा आहरन् अहरन् तेन तेनायजन्त अयजन्त ततः ततो वै वैते ृत्यम् अवृत्यम् पाप्मानम् पाप्मानम् मृत्युम् मृत्युमपहत्य अपहत्य दैवीम् अपहत्येद्यपहत्य दैवीकम् सकुंसदम् सकुंसदमगच्छन् सकुंसदमिति संसदम् अगच्छन् ये य एवम् एवम् विद्वांसः विद्वांसश्चतुर्विपुंशतिरात्रम् चतुर्विपुंशतिरात्रमासते चतुर्विपुंशतिरात्रमिति चतुर्विपुंशतिरात्रम् आसदे वर्त्यम् अवर्त्यमेव एव पाप्मानम् पाप्मानमपहत्य अपहत्य श्रियम् अपहत्येत्यपहत्य श्रियम् गच्छन्ति गच्छन्ति श्रीः श्रीः हिमनुष्यस्य मनुष्यस्य दैवीः दैवी सकुंसत् सकुंसज्योतिः सकुंसदिति संसत् ज्योतिरतिरात्रः अतिरात्रो भवति अतिरात्रवेत्यतिरात्रः भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुभागस्य लोकस्यानुख्याद्यै अनुख्याद्यै पृष्ठ्यः अनुख्याद्या इत्यनुख्याद्भिः पृष्ठ्यः षडः षडो भवति षडः इति षड् अहः भवति षड् षड्वै वा ऋतवः ऋतवः संवत्सरः संवत्सरस्तम् संवत्सर इति संवत्सरः तम् मासाः मासार्धमासाः अर्धमासा ऋतवः अर्धमासा इत्यर्धमासाः ऋतवः प्रविश्य प्रविश्य दैवीम् प्रविश्येति प्राविश्य दैवीकम् सकुंसदम् सकुंसदमगच्छन् सकुंसदमिति संसदम् अगच्छन् ये य एवम् एवम् विद्वांसः विद्वांसश्चतुर्विपुंशतिरात्रम् चतुर्विपुंशतिरात्रमासते चतुर्विपुंशतिरात्रमिति चतुर्विपुंशतिरात्रम् आसते संवत्सरम् संवत्सरमेव संवत्सरमिति संवत्सरम् एव प्रविश्य प्रविश्य वस्यसीम् प्रविश्येति प्राविश्य वस्यसीकम् सकुंसदम् सकुंसदम् गच्छन्ति सकुंसदमिति संसदम् गच्छन्ति त्रयः त्रयस्त्रयस्त्रिपुंशाः त्रयस्त्रिपुंशा अवस्थात् त्रयस्त्रिपुंशा इति त्रयः त्रिपुंशाः अवस्थाद्भवन्ति भवन्ति त्रयः त्रयस्त्रयस्त्रिपुंशाः त्रयस्त्रिपुंशाः परस्तात् त्रयस्त्रिपुंशा इति त्रयः त्रिपुंशाः परस्तात् त्रयस्त्रिपुंशैः त्रयस्त्रिपुंशैरेव त्रयस्त्रिपुंशैरिति त्रयः त्रिपुंशैः एवोभयतः उभयतोऽवर्त्यम् अवर्त्यम् पाप्मानम् पाप्मानमपहत्य अपहत्य दैवीम् अपहत्येद्यपहत्य दैवीकम् सकुंसदम् सकुंसदम् मध्यतः सकुंसदमिति संसदम् मध्यतो गच्छन्ति गच्छन्ति पृष्ठानि पृष्ठानि हि दैवीः दैवी सकुंसत् सकुंसज्जामि सकुंसदिति संसत् जामि वै वा एतत् एतत् कुर्वन्ति कुर्वन्ति यत् यत्त्रयः त्रयस्त्रयस्त्रिपुंशाः त्रयस्त्रिपुंशा अन्वञ्चः त्रयस्त्रिपुंशा इति त्रयः त्रिपुंशाः अन्वञ्चो मध्ये मध्ये निरुक्तः अनिरुक्तो भवति अनिरुक्त इत्यनिः उक्तः भवति तेन तेनाजामि अजाम्योर्ध्वानि ऊर्ध्वानि पृष्ठानि पृष्ठानि भवन्ति भवन्त्यूर्ध्वाः ऊर्ध्वाश्छन्दोमाः छन्दोमा उभाभ्याम् छन्दोमा इति छन्दहामाः उभाभ्यागम् रूपाभ्याम् रूपाभ्यागम् सुवर्गम् स्वर्गम् लोकम् स्वर्गमिति सुभागम् लोकम् यन्ति यन्त्यसत्रम् असत्रम् वै वा एतत् एतद्यत् यदछन्दोमम् अछन्दोमम् यत् अछन्दोममित्यछन्दहामम् यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दहामाः भवन्ति तेन तेन सत्रम् सत्रम् देवताः देवता एव पृष्ठैः पृष्ठैरव अवरुन्धते रुन्धते पशून् पशून्छन्दोमैः छन्दोमैरोजः छन्दोमैरिति छन्दहामैः ओजो वै वीर्यम् वीर्यम् पृष्ठानि पृष्ठानि पशवः पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दहामाः ओजस्येव एव वीर्ये पशुषु पशुषु प्रतिष्ठन्ति तिष्ठन्ति त्रयः त्रयस्त्रयस्त्रिपुंशाः त्रयस्त्रिपुंशा अवस्थात् त्रयस्त्रिपुंशा इति त्रयः त्रिपुंशाः अवस्थाद्भवन्ति भवन्ति त्रयः त्रयस्त्रयस्त्रिपुंशाः त्रयस्त्रिपुंशाः परस्तात् त्रयस्त्रिपुंशा इति त्रयः त्रिपुंशाः परस्तान्मध्ये मध्ये पृष्ठानि पृष्ठान्युरः पुरो वै त्रयस्त्रिपुंशाः त्रयस्त्रिपुंशा आत्मा त्रयस्त्रिपुंशा इति त्रयः त्रिपुंशाः आत्मा पृष्ठानि पृष्ठान्यात्मने आत्मन एव
एव तत् तद्यजमानाः यजमानाः शर्म शर्म नह्यन्ते नह्यन्ते नार्त्यै अनार्त्यै बृहद्रसन्धराभ्याम् बृहद्रसन्धराभ्याण्यन्ति बृहद्रसन्धराभ्यामिति बृहदेरसन्धराभ्याम् यन्तीयम् इयम् वाव वावरसन्धरम् रसन्तरमसौ रसन्तरमिति रसन्धरम् असौ बृहत् बृहदाभ्याम् आभ्यामेव एव यन्ति यन्त्यथोः अथो अनयोः अथो इत्यथोः अनयोरेव एव प्रति प्रतिष्ठन्ति तिष्ठन्त्येते एते वै एते इत्येते वै यज्ञस्य यज्ञस्याञ्जसायनी अञ्जसायनी श्रुति अञ्जसायनी इत्यञ्जसायनी श्रुति ताभ्याम् श्रुति इति श्रुति ताभ्यामेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकञ्यन्ति यन्ति पराञ्चः पराञ्चो वै वा एते एते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकमभ्यारोहन्ति अभ्यारोहन्ति ये अभ्यारोहन्तीत्यभि आरोहन्ति ये प्राचीनानि प्राचीनानि पृष्ठानि पृष्ठान्युपयन्ति उपयन्ति प्रत्यङ् उपयन्तेत्युपायन्ति प्रत्यङ्क्षरः षडः भवति षडः इति षड् भवति प्रत्यवरोढ्ये प्रत्यवरोढ्या अथो प्रत्यवरोढ्या इति प्रति अवरोढ्ये अथो प्रतिष्ठित्यै अथो इत्यथो प्रतिष्ठित्या उभयोः प्रतिष्ठित्या इति प्रतिस्थित्यै उभयोर्लोकयोः लोकयोरुद्ध्वा ऋद्ध्वोद् उत्तिष्ठन्ति तिष्ठन्ति त्रिवृतः त्रिवृतोऽधि त्रिवृत इति त्रिवृतः अधित्रिवृतम् त्रिवृतमुप त्रिवृतमिति त्रिवृतम् उपयन्ति यन्ति स्तोमानाम् स्तोमानागुम् सम्पत्यै सम्पत्यै प्रभवाय सम्पत्यादि सम्पत्यै प्रभवाय ज्योतिः प्रभवायेति प्रभवाय ज्योतिरग्निष्टोमः अग्निष्टोमो भवति अग्निष्टोम इत्यग्ने स्तोमः भवत्ययम् अयम् वाव वावसः स क्षयः क्षयोऽस्मात् अस्मादेव एव तेन येन क्षयात् क्षयान्न नयन्ति यन्ति चतुर्विंशतिरात्रः चतुर्विंशतिरात्रो भवति चतुर्विंशतिरात्र इति चतुर्विंशतिरात्रः भवति चतुर्विंशतिः चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः संवत्सरः संवत्सर इति संवत्सरः संवत्सरस्वर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुभागः लोकः संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुभागे लोके प्रति प्रतिष्ठन्ति तिष्ठन्त्यथो अथो चतुर्विंशत्यक्षरा अथो इत्यथो चतुर्विंशत्यक्षरा गायत्री चतुर्विंशत्यक्षरे चतुर्विंशति अक्षरः गायत्री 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 ब्रह्मवर्चसम् ब्रह्मवर्चसम् गायत्र्या ब्रह्मवर्चसमिति ब्रह्मवर्चसम् गायत्र्यैव एव ब्रह्मवर्चसम् ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवरुन्धते रुन्धते अतिरात्रौ अतिरात्रा अभितः अतिरात्राविद्यति रात्रौ अभितो भवतः भवतो ब्रह्मवर्चसस्य ब्रह्मवर्चसस्य परिगृहीत्यै ब्रह्मवर्चसस्य इति ब्रह्मवर्चसस्य परिगृहीत्यादि परिगृहीत्यै रक्षाभि वा इयम् इयमलोमका अलोमकासीत् आसीत् सा कामयत अकामयत औषधीभिः ओषधेभिर्वनस्पतिभिः ओषधेभिरित्योषधेभिः वनस्पतिभिः प्र वनस्पतिभिरिति वनस्पतिभिः प्रजायेय जायेयेति इति सा सैताः एतास्त्रिपुंशतम् त्रिपुंशतम् रात्रीः रात्रिरपश्यत् अपश्यत्ततः ततो वै वरायम् इयमौषधीभिः ओषधेभिर्वनस्पतिभिः ओषधेभिरित्योषधेभिः वनस्पतिभिः प्र वनस्पतिभिरिति वनस्पतिभिः प्राजायत अजायत ये ये प्रजाकामाः प्रजाकामाः पशुकामाः प्रजाकामा इति प्रजाकामाः पशुकामाः स्युः पशुकामा इति पशुकामाः स्युस्ते त एताः एता आसीरन् आसीरन् प्रैव एव जायन्ते जायन्ते प्रजया प्रजया पशुभिः प्रजयति प्रजया पशुभिरियम् पशुभिरिति पशुभिः इयम् वै वा अक्षुध्यत् अक्षुध्यत्सा सैताम् एताम् विराजम् विराजमपश्यत् विराजमिति विराजम् अपश्यत्ताम् तामात्मन् आत्मन् धित्वा धित्वान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवारुन्ध अरुन्धौषधीः ओषधीर्वनस्पतीन् वनस्पतीन् प्रजाम् प्रजाम् पशून् प्रजामिति प्राजाम् पशून् तेन तेनावर्धत अवर्धत सा जयमानम् जयमानम् महिमानम् महिमानमगच्छत् अगच्छद्ये एवम् एवम् विद्वागुंसः विद्वागुंस एताः एता आसते आसते विराजम्
विराजमेव विराजमिति वीराजम् एवात्मन् आत्मन् धित्वा धित्वान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते वर्धन्ते वर्धन्ते प्रजया प्रजया पशुभिः प्रजयति प्राजयाः पशुभिर्जयमानम् पशुभिरिति पशुभिः जयमानम् महिमानम् महिमानम् गच्छन्ति गच्छन्ति ज्योतिः ज्योतिरतिरात्रः अतिरात्रो भवति अतिरात्र इत्यति रात्रः भवति सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्यानुख्यात्यै अनुख्यात्यै पृष्ठः अनुख्यात्या इत्यनोख्यात्यैः पृष्ठ्यः षडः षडहो भवति षडः इति षट् अहः भवति षट् षड्वै ऋतवः ऋतवः षट् षट्पृष्ठानि पृष्ठानि पृष्ठैः पृष्ठैरेव एवर्तून् ऋतोनन्वारोहन्ति अन्वारोहन्ति ऋतुभिः अन्वारोहन्ति इत्यनो आरोहन्ति ऋतुभिः संवत्सरम् ऋतुभिरित्युतोभिः संवत्सरम् ते संवत्सरमिति संवत्सरम् ते संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव प्रति प्रतिष्ठन्ति तिष्ठन्ति त्रयस्त्रिपुंशात् त्रयस्त्रिपुंशात् त्रयस्त्रिपुंशम् त्रयस्त्रिपुंशादिति त्रयः त्रिपुंशात् त्रयस्त्रिपुंशमुप त्रयस्त्रिपुंशमिति त्रयः त्रिपुंशम् उपयन्ति यन्ति यज्ञस्य यज्ञस्य सन्तत्यै सन्तत्या अथो सन्तत्या इति सन्तत्यैः अथो प्रजापतिः अथो इत्यथो प्रजापतिर्वै प्रजापतिरिति प्रजापतिः वै त्रयस्त्रिपुंशः त्रयस्त्रिपुंशः प्रजापतिम् त्रयस्त्रिपुंश इति त्रयः त्रिपुंशः प्रजापतिमेव प्रजापतिमिति प्रजापतिम् एव आरभन्ते रभन्ते प्रतिष्ठित्यै प्रतिष्ठित्यै तृणवः प्रतिष्ठित्या इति प्रतिष्ठित्यैः तृणवो भवति तृणव इति त्रिणवः भवति विजित्यै विजित्या एकविपुंशः विजित्या इति वीजित्यैः एकविपुंशो भवति एकविपुंश इत्येकविपुंशः भवति प्रतिष्ठित्यै प्रतिष्ठित्या अथो प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो ऋचम् अथो यद्यथो ऋचमेव एवात्मन् आत्मन् दधते दधते द्रवृत् त्रिवृदग्निष्ठुत् त्रिवृदिति त्रिवृत् अग्निष्ठुद्भवति अग्निष्ठुदित्यग्निष्ठुत् भवति पाप्मानम् पाप्मानमेव एव तेन एननिः यद्दहन्ते दहन्तेऽथोः अथो तेजः अथो यद्यथोः तेजो वै वै त्रिवृत् त्रिवृत्तेजः त्रिवृदिति त्रिवृत् तेज एव एवात्मन् आत्मन् दधते दधते पञ्चदशः पञ्चदश इन्द्रस्तोमः पञ्चदश इति पञ्चदशः इन्द्रस्तोमो भवति इन्द्रस्तोम इति इन्द्रस्तोमः भवति इन्द्रियम् इन्द्रियमेव एवाव अवरुन्धते रुन्धते सप्तदशः सप्तदशो भवति सप्तदश इति सप्तादशः भवत्यन्नाद्यस्य अन्नाद्यस्यावरुद्ध्यै अन्नाद्यस्येत्यन्नाद्यस्य अवरुद्ध्या अथो अवरुद्ध्या इत्यवरुद्ध्यैः अथो प्र अथो इत्यथोः प्रैव एव तेन तेन जायन्ते जायन्त एकविपुंशः एकविपुंशो भवति एकविपुंश इत्येकविपुंशः भवति प्रतिष्ठित्यै प्रतिष्ठित्या अथो प्रतिष्ठित्या इति प्रतिष्ठित्यैः अथो ऋचम् अथो इत्यथोः ऋचमेव एवात्मन् आत्मन् दधते दधते चतुर्विपुंशः चतुर्विपुंशो भवति चतुर्विपुंश इति चतुः विपुंशः भवति चतुर्विपुंशतिः चतुर्विपुंशतिरर्धमासाः चतुर्विपुंशतिरिति चतुः विपुंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरः संवत्सरः संवत्सर इति संवत्सरः संवत्सरः सुवर्गः संवत्सर इति संवत्सरः सुवर्गो लोकः सुवर्ग इति सुवहागः लोकः संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुवहागे लोके प्रति प्रतिष्ठन्ते तिष्ठन्तिथो अथो एषः अथो इत्यथोः एष वै वै विशूवान् विशूवान् विशूवन्तः विशूवानिति विशूवान् विशूवन्तो भवन्ति विशूवन्त इति विशूवन्तः भवन्ति ये य एवम् एवम् विद्वांसः विद्वांस एताः एता आसते आसते चतुर्विपुंशात् चतुर्विपुंशात् पृष्ठानि चतुर्विपुंशादिति चतुः विपुंशात् पृष्ठान्युप उपयन्ति यन्ति संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव प्रतिष्ठाय प्रतिष्ठाय देवताः प्रतिष्ठाय इति प्रतिष्ठाय देवता अभ्यारोहन्ति अभ्यारोहन्ति त्रयस्त्रिपुंशात् अभ्यारोहन्ति इत्युभि आरोहन्ति त्रयस्त्रिपुंशात् त्रयस्त्रिपुंशम् त्रयस्त्रिपुंशादिति त्रयः त्रिपुंशात् त्रयस्त्रिपुंशमुप त्रयस्त्रिपुंशमिति त्रयः त्रिपुंशम् उपयन्ति यन्ति त्रयस्त्रिपुंशत् त्रयस्त्रिपुंशद्वै त्रयस्त्रिपुंशदिति त्रयः त्रिपुंशत् वै देवताः देवता देवतासु देवताः स्वेव एव प्रति प्रतिष्ठन्ति तिष्ठन्ति तृणवः तृणवो भवति तृणव इति त्रिणवः भवति इमे इमे वै वै लोकाः
लोकास्त्रिणवः त्रिणव एषु त्रिणव इति त्रिणवः एष्वेव एव लोकेषु लोकेषु प्रतिष्ठन्ति तिष्ठन्ति द्वौ वावेकविपुंसौ एकविपुंसौ भवतः एकविपुंसावित्येका विपुंसौ भवतः प्रतिष्ठत्यै प्रतिष्ठत्या अथो प्रतिष्ठत्या इति प्रतिष्ठत्यै अथो रुचम् अथो इत्यथो रुचमेव एवात्मन् आत्मन् दधते दधते बहवः बहवः षोडशिनः षोडशिनः भवन्ति भवन्ति तस्मात् तस्माद्बहवः बहवः प्रजासु प्रजासु वृषाणः प्रजास्विति प्राजासु वृषाणो यत् यदेते एते स्तोमाः स्तोमाभिरिशक्ताः यदि शक्ता भवन्ति यदि शक्ता इति वि अतिशक्ताः भवन्ति तस्मात् तस्मादियम् इयमौषधेभिः ओषधेभिर्वनस्पतिभिः ओषधेभिरित्योषधेभिः वनस्पतिभिर्यतिशक्ता वनस्पतिभिरिति वनस्पतिभिः यदि शक्ता यदि षज्यन्ते यदि शक्तेति वि अतिशक्ता यदि षज्यन्ते प्रजयाः यदि षज्यन्त इति वि अतिषज्यन्ते प्रजया पशुभिः प्रजयेति प्राजयाः पशुभिर्ये पशुभिरिति पशुभिः एवम् एवम् विद्वागुंसः विद्वागुंस एताः एता आसते आसते क्लुप्ताः अक्लुप्ता वै वा एते एते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् यन्ति यन्त्युच्चावचान् उच्चावचान् हि स्तोमान् स्तोमानुपयन्ति उपयन्ति यत् उपयन्तीति पायन्ति यदेते एत ऊर्ध्वाः ऊर्ध्वाः क्लुप्ताः क्लुप्ताः स्तोमाः स्तोमा भवन्ति भवन्ति क्लुप्ताः क्लुप्ता एव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकयन्ति यन्त्युभयोः उभयोरेभ्यः एभ्यो लोकयोः लोकयोः कल्पते कल्पते त्रिपुंशत् त्रिपुंशदेताः एतास्त्रिपुंशदक्षरा त्रिपुंशदक्षरा विराट् त्रिपुंशदक्षरेति त्रिपुंशद् अक्षराः विराडन्नम् विराडिति वीराट् अन्नम् विराट् विराड्विराजाः विराडिति वीराट् विराज इव विराजेति वीराजाः एवान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धतेति रात्रौ अधिरात्रावभितः अधिरात्रावित्यति रात्रौ अभितो भवतः भवतोऽन्नाद्यस्य अन्नाद्यस्य परिगृहेद्यै अन्नाद्यस्येत्यन्नाद्यस्य परिगृहेद्या इति परिगृहेद्यैः प्रजापतिः स्वर्गम् प्रजापतिरिति प्रजापतिः स्वर्गम् लोकम् स्वर्गमिति सुवहागम् लोकमयीत् ऐत्तम् त्वम् देवाः एवा येन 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 छन्दसा येन येनेति येन येन छन्दसा नो अनुप्र प्रायुञ्जत अयुञ्जत तेन येन न नात्मवन् आत्मवन्ते त एताः एताद्वात्रिपुंशतम् द्वात्रिपुंशतकम् रात्रीः रात्रीरपश्यन् अपश्यन् द्वात्रिपुंशदक्षरा द्वात्रिपुंशदक्षरानुष्टुक द्वात्रिपुंशदक्षरेति द्वात्रिपुंशद अक्षराः अनुष्टुरानुष्टुभः अनुष्टुगित्यनोऽस्तुक आनुष्टुभः प्रजापतिः आनुष्टुभ इत्यानोऽस्तुभः प्रजापतिः स्वेन प्रजापतिरिति प्रजापतिः स्वेनैव एव छन्दसा छन्दसा प्रजापतिम् प्रजापतिमाप्त्वा प्रजापतिमिति प्रजापतिम् आप्त्वाभ्यारुह्य अभ्यारुह्य सुवर्गम् अभ्यारुह्येत्यभि आरुह्य सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमायन् आयनये य एवम् एवम् विद्वागुंसः विद्वागुंस एताः एता आसते आसते द्वात्रिपुंशद् द्वात्रिपुंशदेताः एताद्वात्रिपुंशदक्षरा द्वात्रिपुंशदक्षरानुष्टुक द्वात्रिपुंशदक्षरेति द्वात्रिपुंशद अक्षराः अनुष्टुगानुष्टुभः अनुष्टुगित्यनोऽस्तुक आनुष्टुभः प्रजापतिः आनुष्टुभ इत्यानोऽस्तुभः प्रजापतिस्वेन प्रजापतिरिति प्रजापतिः स्वेनैव एव छन्दसा छन्दसा प्रजापतिम् प्रजापतिमाप्त्वा प्रजापतिमिति प्रजापतिम् आप्त्वा श्रियम् श्रियम् गच्छन्ति गच्छन्ति श्रीः श्रीः हि मनुष्यस्य मनुष्यस्य सुवर्गः सुवर्गो लोकः सुवर्ग इति सुवहागः लोको द्वात्रिपुंशद् द्वात्रिपुंशदेताः एताद्वात्रिपुंशदक्षरा द्वात्रिपुंशदक्षरानुष्टुग् द्वात्रिपुंशदक्षरेति द्वात्रिपुंशद अक्षराः अनुष्टुग्वाग् अनुष्टुगित्यनोऽस्तुग् वागनुष्टुप् अनुष्टुप् सर्वाः अनुष्टुमित्यनोऽस्तुप् सर्वामेव एव वाचम् वाचमाप्नुवन्ति आप्नुवन्ति सर्वे सर्वे वाचः वाचोपधिकारः अधिकारो भवन्ति भवन्ति सर्वे सर्वे हि श्रियम् श्रियम् गच्छन्ति गच्छन्ति ज्योतिः ज्योतिर्गौः गौरायुः आयुरिति इति त्र्यहाः त्र्यः भवन्ति त्र्यः इति त्र्यहाः भवन्तीयम् इयम् वाव वावज्योतिः ज्योतिरन्तरिक्षम् अन्तरिक्षङ्गौः गौरसौ असा वायुः आयुरिमान् इमानेव
एव लोकान् लोकानभ्यारोहन्ति अभ्यारोहन्त्यभिपूर्वम् अभ्यारोहन्त्येत्यभि आरोहन्ति अभिपूर्वम् त्र्यहाः अभिपूर्वमित्यभि पूर्वम् त्र्यहा भवन्ति त्र्यहा इति त्रि अहाः भवन्त्यभिपूर्वम् अभिपूर्वमेव अभिपूर्वमित्यभि पूर्वम् एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति अभ्यारोहन्ति बृहद्रसन्तराभ्याम् अभ्यारोहन्ति इत्यभि आरोहन्ति बृहद्रसन्तराभ्यायन्ति बृहद्रसन्तराभ्यामिति बृहद्रसन्तराभ्याम् यन्तीयम् इयम् वाव वावरसन्तरम् रसन्तरमसौ रसन्तरमिति रसन्तरम् असौ बृहद् बृहदाभ्याम् आभ्यामेव एव यन्ति यन्त्यथोः अथो अनयोः अथो इत्यथोः अनयोरेव एव प्रति प्रतिष्ठन्ति तिष्ठन्त्येते एते वै एते इत्येते वै यज्ञस्य यज्ञस्यानञ्जसायिनी अञ्जसायिनी श्रुति अञ्जसायिनी इत्यञ्जसायिनी श्रुतीदाभ्याम् श्रुति इति श्रुति ताभ्यामेव एव सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकञ्यन्ति यन्ति पराञ्चः पराञ्चो वै वा एते एते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमभ्यारोहन्ति अभ्यारोहन्ति ये अभ्यारोहन्तीत्यभि आरोहन्ति ये पराचः पराचस्त्र्यहान् त्र्यहान् उपयन्ति त्र्यहानिति त्रि अहान् उपयन्ति प्रत्यङ् उपयन्तीत्युपायन्ति प्रत्यङ्ग्र्यहः त्र्यहो भवति त्र्यः इति त्र्यः भवति प्रत्यवरूढ्ये प्रत्यवरूढ्या अथो प्रत्यवरूढ्या इति प्रति अवरूढ्ये अथो प्रतिष्ठित्ये अथो इत्यथो प्रतिष्ठित्या उभयोः प्रतिष्ठित्या इति प्रतिस्थितिः उभयोर्लोकयोः लोकयोरुद्ध्वा रुद्ध्वोत् उत्तिष्ठन्ति तिष्ठन्ति द्वात्रिकंशद् द्वात्रिकंशदेताः एतास्तासाम् तासाम् याः यास्त्रिकंशत् त्रिकंशत् त्रिकंशदक्षरा त्रिकंशदक्षरा विराट् त्रिकंशदक्षरेति त्रिकंशद अक्षराः विराडन्नम् विराडिति वीराट् अन्नम् विराट् विराट् विराजाः विराडिति वीराट् विराजैव विराजेति वीराजाः एवान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते ये द्वे ये इति ये द्वे अहोरात्रे द्वे इति द्वे अहोरात्रे एव अहोरात्रे इत्यहः रात्रे एव ते ते उभाभ्याम् ते इति ते उभाभ्यागम् रूपाभ्याम् रूपाभ्यागम् सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकञ्यन्ति यन्दितिरात्रौ अतिरात्रा अभितः अतिरात्रा विद्यति रात्रौ अभितो भवतः भवतः परिगृहेद्यै परिगृहेद्या इति परिगृहेद्यैः द्वे वाव द्वे इति द्वे वावदेवसत्रे देवसत्रे द्वादशाः देवसत्रे इति देवासत्रे द्वादशाहश्च द्वादशाः इति द्वादशाः चैव एव त्रयस्त्रिपुंशदः त्रयस्त्रिपुंशदःश्च त्रयस्त्रिपुंशदः इति त्रयस्त्रिपुंशद् अह चये य एवम् एवम् विद्वागुंसः विद्वागुंसस्त्रयस्त्रिपुंशदहम् त्रयस्त्रिपुंशदहमासदे त्रयस्त्रिपुंशदहमिति त्रयस्त्रिपुंशद् अहम् आसदे साक्षात् साक्षादेव साक्षादिति साक्षात् एव देवताः देवता अभ्यारोहन्ति अभ्यारोहन्ति यथा अभ्यारोहन्त्येत्यभि आरोहन्ति यथा खलु खलु वै वै श्रेयान् श्रेयानभ्यारूढः अभ्यारूढः कामयते अभ्यारूढ इत्यभि आरूढः कामयते तथा तथा करोति करोति यदि यद्यपविध्यति अपविध्यति पापीयान् अपविध्यति इत्यपाविध्यति पापीयान् भवति भवति यदि यदि न नापविध्यति अपविध्यति सदृङ् अपविध्यति इत्यपाविध्यति सदृङ्ये सदृङ्गिति सादृङ् य एवम् एवम् विद्वांसः विद्वांसस्त्रयस्त्रिपुंशदहम् त्रयस्त्रिपुंशदहमासते त्रयस्त्रिपुंशदहमिति त्रयस्त्रिपुंशद् अहम् आसदेवि विपाप्मनाः पाप्मना भ्रातृव्येण भ्रातृव्येण आवर्तन्ते वर्तन्ते अहर्भाजः अहर्भाजो वै अहर्भादैर्त्यः भाजः वा एताः एता देवाः देवा अग्रे अग्रहा आहरन् अहरन्नः अहरेकः एको भजत अभजताः अहरेकः एकस्ताभिः ताभिर्वै वै ते ते प्रवाहुग प्रवाहुगार्ध्वमन् प्रवाहुगिति प्रावाहुग आर्ध्वमनये यदेवम् एवम् विद्वागुंसः विद्वागुंसस्त्रयस्त्रिपुंशदहम् त्रयस्त्रिपुंशदहमासदे त्रयस्त्रिपुंशदहमिति त्रयस्त्रिपुंशद् अहम् आसदे सर्वे सर्व एव प्रवाहुग प्रवाहुगृध्वन्ति प्रवाहुरिति प्रावाहुग गृध्वन्ति सर्वे सर्वे ग्रामणीयम् ग्रामणीयम् ग्रामणीयमिति ग्रामणीयम् प्राप्नुवन्ति आप्नुवन्ति पञ्चाहाः पञ्चाः भवन्ति पञ्चाः इति पञ्चाहाः भवन्ति पञ्च पञ्च वै वा ऋतवः ऋतवः संवत्सरः स
संवत्सर ऋतुषु संवत्सर इति संवत्सरः ऋतुष्वेव एव संवत्सरे संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतिष्ठन्ति तिष्ठन्त्यथो अथो पञ्चाक्षरा अथो विद्यथो पञ्चाक्षरा पङ्क्तिः पञ्चाक्षरेति पञ्चाक्षराः पङ्क्तिः पान्तः पान्तो यज्ञः यज्ञो यज्ञम् यज्ञमेव एवाव अवरुन्धते रुन्धते त्रीणि त्रीण्याश्विनानि आश्विनानि भवन्ति भवन्ति त्रयः त्रय इमे इमे लोकाः लोका येषु येष्वेव एव लोकेषु लोकेषु प्रति प्रतिष्ठन्ति तिष्ठन्त्यथो अथो त्रीणि अथो इद्यथो त्रीणि वै वै यज्ञस्य यज्ञस्येन्द्रियाणि इन्द्रियाणि तानि तान्येव एवाव अवरुन्धते रुन्धते विश्वजित् विश्वजिद्भवति विश्वजिदिति विश्वाजित् भवत्यन्नाद्यस्य अन्नाद्यस्यावरुद्ध्यै अन्नाद्यस्येत्यन्नाद्यस्य अवरुद्ध्यै सर्वपृष्ठः अवरुद्ध्या इत्यवरुद्ध्यैः सर्वपृष्ठो भवति सर्वपृष्ठ इति सर्वापृष्ठः भवति सर्वस्य सर्वस्याभिजित्यै अभिजित्यै वाग् अभिजित्या इत्यभिजित्यैः वाग्वै वै द्वादशाः द्वादशाहो यत् द्वादशाः इति द्वादशाः यत्पुरस्तात् पुरस्ताद्वादशाहम् द्वादशाहमुपेयुः द्वादशाहमिति द्वादशाः उपेयुरनाप्ताम् उपेयुरित्युपायुः अनाप्ताम् वाचम् वाचमुप उपेयुः ययुरुपदासुका उपदासुकैषाम् उपदासुकेत्युपदासुका येषाम् वाग् वाक् स्यात् स्यादुपरिष्टात् उपरिष्टाद्वादशाहम् द्वादशाहमुप द्वादशाहमिति द्वादश अहम् उपयन्ति यन्त्याप्ताम् आप्तामेव एव वाचम् वाचमुप उपयन्ति यन्ति तस्मात् तस्मादुपरिष्टात् उपरिष्टाद्वाचा वाचा वदामः वदामो वान्तरम् अवान्तरम् वै अवान्तरमित्यवान्तरम् वै दशरात्रेण दशरात्रेण प्रजापतिः दशरात्रेणेति दशरात्रेण प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्राजाः असृजत यद् यद्दशरात्रः दशरात्रो भवति दशरात्र इति दशरात्रः भवति प्रजाः प्रजा एव प्रजा इति प्राजाः एव तत् तद्यजमानाः यजमानाः सृजन्ते सृजन्त एताम् एताकम् ह वै वा उदङ्कः उदङ्कः शौल्बायनः शौल्बायनः सत्रस्य सत्रस्यर्ध्यम् ऋद्धिमुवाच उवाच यत् यद्दशरात्रः दशरात्रो यत् दशरात्र इति दशरात्रः यद्दशरात्रः दशरात्रो भवति दशरात्र इति दशरात्रः भवति सत्रस्य सत्रस्यर्ध्यै ऋद्ध्या अथो अथो यत् अथो इत्यथो यदेव एव पूर्वेषु पूर्वेष्वहस्सु अहस्सु विलोम अहस्वित्यहसु विलोम क्रियते विलोमेति विलोम क्रियते तस्य तस्यैव एवैषा एषा शान्तिः शान्तिर्द्विनीकाः द्विनीका वै द्विनीका इति द्वि अनीकाः वा एताः एता रात्र्यः रात्र्यो यजमानाः यजमाना विश्वजित् विश्वजित् सः विश्वजिदिति विश्वाजित् सः अतिरात्रेण अतिरात्रेण पूर्वाः अतिरात्रेणेत्यति रात्रेण पूर्वा षोडश षोडश सः सः अतिरात्रेण अतिरात्रेणोत्तराः अतिरात्रेणेत्यति रात्रेण उत्तरा षोडश उत्तरा इत्युदराः षोडश ये एवम् एवम् विद्वागुंसः विद्वागुंसस्त्रयस्त्रिगुंशदहम् त्रयस्त्रिगुंशदहमासदे त्रयस्त्रिगुंशदहमिति त्रयस्त्रिगुंशदहम् आसत आ ऐषाम् येषाम् द्विनीका द्विनीका प्रजा द्विनीकेति द्वि अनीका प्रजा जायते जायति प्राजा जायतेति रात्रौ अतिरात्रावभितः अतिरात्रावित्यति रात्रौ अभितो भवतः भवतः परिगृहेद्वि परिगृहेद्यादि परिगृहेद्यैः आदित्या अकामयन्त अकामयन्त सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमियाम इयामेति इति ते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् न प्राजानन् अजानन् न सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमायन् आयन्ते तदेताम् एतकम् षट्त्रकम् षद्रात्रम् षट्त्रकम् षद्रात्रमपश्यन् षट्त्रकम् षद्रात्रमिति षट्त्रकम् षद्रात्रम् अपश्यन्तम् तमा आहरन् अहरन्तेन तेनायजन्त अयजन्ततः ततो वै वै ते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् प्राजानन् अजानन् सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमायन् आयनये यदेवम् एवम् विद्वागुंसः विद्वागुंसः षट्त्रिगुंशद्रात्रम् षट्त्रिगुंशद्रात्रमासते षट्त्रिगुंशद्रात्रमिति षट्त्रिगुंशद्रात्रम् आसते सुवर्गम् सुवर्गमेव सुवर्गमिति सुवहागम् एव लोकम् लोकम्
प्रजानन्ति जानन्ति सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकम् यन्ति यन्ति ज्योतिः ज्योतिरतिरात्रः अतिरात्रो भवति अतिरात्र इत्यपि रात्रः भवति ज्योतिः ज्योतिरेव एव पुरस्तात् पुरस्ताद्दधते दधते सुवर्गस्य सुवर्गस्य लोकस्य सुवर्गस्येति सुभागस्य लोकस्यानुख्यात्यै अनुख्यात्यै षडहाः अनुख्यात्या इत्यनुख्यात्यै षडः भवन्ति षडः इति षड् अहाः भवन्ति षड् षड्वै वा ऋतवः ऋतव ऋतुषु ऋतुष्वेव एव प्रति प्रतिष्ठन्ति तिष्ठन्ति चत्वारः चत्वारो भवन्ति भवन्ति चतस्रः चतस्रो दिशः दिशो दिक्षु दिक्ष्वेव एव प्रति प्रतिष्ठन्ति तिष्ठन्ति असत्रम् असत्रम् वै वा एतत् एतद्यत् यदछन्दोमम् अछन्दोमम् यत् अछन्दोममित्यछन्दहामम् यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दहामाः भवन्ति तेन तेन सत्रम् सत्रम् देवताः देवता एव एव पृष्ठैः पृष्ठैरव अवरुन्धते रुन्धते पशून् पशून् छन्दोमैः छन्दोमैरोजः छन्दोमैरिति छन्दहामैः ओजो वै वै वीर्यम् वीर्यम् पृष्ठानि पृष्ठानि पशवः पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दहामाः ओजस्येव एव वीर्ये वीर्ये पशुषु पशुषु प्रति प्रतिष्ठन्ति तिष्ठन्ति षट्त्रिंशद्रात्रः षट्त्रिंशद्रात्रो भवति षट्त्रिंशद्रात्र इति षट्त्रिंशद् रात्रः भवति षट्त्रिंशदक्षरा षट्त्रिंशदक्षरा बृहति षट्त्रिंशदक्षरे षट्त्रिंशदक्षरा बृहती वार्हताः वार्हताः पशवः पशवो बृहत्या बृहत्यैव एव पशून् पशूनव अवरुन्धते रुन्धते बृहति बृहति छन्दसा छन्दसा विस्वाराज्यम् स्वाराज्यमाश्नुत स्वाराज्यमिति स्वाराज्यम् आश्नुताश्नुरे अश्नुते स्वाराज्यम् स्वाराज्यञ्ये स्वाराज्यमिति स्वाराज्यम् य एवम् एवम् विद्वागुंसः विद्वागुंसः षट्त्रिंशद्रात्रम् षट्त्रिंशद्रात्रमासते षट्त्रिंशद्रात्रमिति षट्त्रिंशद् रात्रम् आसते सुवर्गम् सुवर्गमेव स्वर्गमिति सुवहागम् एव लोकम् लोकङ्गन्ति यन्दिति रात्रौ अतिरात्रावभिधः अतिरात्रावित्यति रात्रौ अभितो भवतः भवतः सुवर्गस्य स्वर्गस्य लोकस्य स्वर्गस्येति सुवहागस्य लोकस्य परिगृहीत्यै परिगृहीत्या इति परिगृहीत्यैः वसिष्ठो हतपुत्रः हतपुत्रो कामयत हतपुत्र इति हतापुत्रः अकामयत विन्देज विन्देजप्रजाम् प्रजामभि प्रजामिति प्राजाम् अभिसौदासान् सौदासान् भवेयम् भवेयमिति इति सः स एतम् एतमेकस्मान्नपञ्चाशम् एकस्मान्नपञ्चाशमपश्यत् एकस्मान्नपञ्चाशमित्येकस्मात् नपञ्चाशम् अपश्यत्तम् तमा आहरत् अहरत्तेन तेनायजत अयजतः ततो वै वै सः सोऽविन्दत अविन्दत प्रजाम् प्रजामभि प्रजामिति प्राजाम् अभिसौदासान् सौदासानभवत् अभवद्ये यदेवम् एवम् विद्वागुंसः विद्वागुंस एकस्मान्नपञ्चाशम् एकस्मान्नपञ्चाशमासते एकस्मान्नपञ्चाशमित्येकस्मात् नपञ्चाशम् आसते विन्दन्ते विन्दन्ते प्रजाम् प्रजामभि प्रजामिति प्राजाम् अभिभ्रातृव्यान् भ्रातृव्यान् भवन्ति भवन्ति त्रयः त्रयस्त्रिवृतः त्रिवृतोऽग्निष्टोमाः त्रिवृत इति त्रिवृतः अग्निष्टोमा भवन्ति अग्निष्टोमा इत्यग्निस्तोमाः भवन्ति वज्रस्य वज्रस्यैव एव मुखम् मुखपुंसम् सद्दिश्यन्ति षन्त्यदश अशपञ्चदशाः पञ्चदशा भवन्ति पञ्चदशादिपञ्चादशाः भवन्ति पञ्चदशः पञ्चदशो वज्रः पञ्चदश इति पञ्चादशः वज्रो वज्रम् वज्रमेव एव भ्रातृव्येभ्यः भ्रातृव्येभ्यः प्रहरन्ति हरन्ति षोडशिमत् षोडशिमद्दशमम् षोडशिमदिति षोडशीमत् दशममहः अहर्भवति भवति वज्रे वज्र एव वीर्यम् वीर्यम् दधति दधति द्वादश द्वादश सप्तदशाः सप्तदशा भवन्ति सप्तदशा इति सप्तादशाः भवन्त्यन्नाद्यस्य अन्नाद्यस्यावृद्ध्यै अन्नाद्यस्येत्यन्नाद्यस्य अवरुध्या अथो अवरुध्या इत्यवरुद्ध्यै अथो प्र अथो इत्यथो प्रैव एव तैः तैर्जायन्ते जायन्ते वृष्ट्यः वृष्ट्यः षडः षडः भवति षडः इति षड् अहः भवति षड् षड्वै वा ऋतवः ऋतवः षट् षट्पृष्ठानि पृष्ठानि पृष्ठैः पृष्ठैरेव एवर्तून् ऋतोरन्वारोहन्ति अन्वारोहन्ति ऋतुभिः अन्वारोहन्तेत्यो आरोहन्ति ऋतुभिः संवत्सरम्
ऋतुभिर्ऋतुभिः संवत्सरम् ते संवत्सरमिति संवत्सरम् ते संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव प्रतिष्ठन्ति तिष्ठन्ति द्वादश द्वादशैकविपुंसाः एकविपुंसा भवन्ति एकविपुंसा इत्येकविपुंसाः भवन्ति प्रतिष्ठिद्यि प्रतिष्ठिद्या अथो प्रतिष्ठेत्या इति प्रतिष्ठित्यि अथो रुचम् अथो इत्यथो रुचमेव एवात्मन् आत्मन् दधते दधते बहवः बहवः षोडशिनः षोडशिना भवन्ति भवन्ति विजित्यि विजिद्यै षड् विजिद्या इति विजिद्यैः षडा अश्विनानि आश्विनानि भवन्ति भवन्ति षड् षड्वै वा ऋतवः ऋतव ऋतुषु ऋतुष्वेव एव प्रतिष्ठन्ति तिष्ठन्त्यूनातिरिक्ताः ऊनातिरिक्ता वि ऊनातिरिक्ता इत्यूनातिरिक्ताः वा एताः एता रात्र्यः रात्र्य ऊनाः ऊनास्तत् अद्यत् यदेकस्यै एकस्यै न पञ्चाशत् पञ्चाशदतिरिक्ताः अतिरिक्तास्तत् अतिरिक्ता इत्यतिरिक्ताः तद्यत् यद्भूयसीः भूयसी अष्टाचत्वारिंशतः अष्टाचत्वारिंशत ऊनात् अष्टाचत्वारिंशत इत्यष्टाचत्वारिंशतः ऊनाच्च च खलु खलु वै वा अतिरिक्तात् अतिरिक्ताच्च अतिरिक्तादिद्यतिरिक्तात् च प्रजापतिः प्रजापतिः प्रजापतिरिति प्रजापतिः प्राजायत अजायत ये ये प्रजाकामाः प्रजाकामाः पशुकामाः प्रजाकामा इति प्रजाकामाः पशुकामाः स्युः पशुकामा इति पशुकामाः स्युस्ते न एताः एतासीरन् आसीरन् प्रैव एव जायन्ते जायन्ते प्रजया प्रजया पशुभिः प्रजयति प्राजयाः पशुभिर्वैराजः पशुभिरिति पशुभिः वैराजो वै वा एषः एष यज्ञः यज्ञो यत् यदेकस्मान्न पञ्चाशः एकस्मान्न पञ्चाशो ये एकस्मान्न पञ्चाश इत्येकस्मात् न पञ्चाशः एवम् एवम् विद्वांसः विद्वांस एकस्मान्न पञ्चाशम् एकस्मान्न पञ्चाशमासते एकस्मान्न पञ्चाशमित्येकस्मात् न पञ्चाशम् आसते विराजम् विराजमेव विराजमिति विराजम् एव गच्छन्ति गच्छन्त्यन्नादाः अन्नादा भवन्ति अन्नादा इत्यन्नादाः भवन्ति अतिरात्रौ अतिरात्रामभिधः अतिरात्रामित्यति रात्रौ अभितो भवतः भवतोऽन्नाद्यस्य अन्नाद्यस्य परिगृहीत्यै अन्नाद्यस्यैत्यन्नाद्यस्य परिगृहीत्यादि परिगृहीत्यै संवत्सराय दीक्षिष्यमाणाः संवत्सरायेति संवत्सराय दीक्षिष्यमाणा एकाष्टकायाम् एकाष्टकायाम् दीक्षेरन् एकाष्टकायामित्येकाष्टकायाम् दीक्षेरन्नेषा एषा वै वै संवत्सरस्य संवत्सरस्य पत्नीः संवत्सरस्येति संवत्सरस्य पत्नी यत् यदेकाष्टका एकाष्टकैतस्याः एकाष्टकेद्येकाष्टका एतस्याम् वै वा एषः एष एताम् एताकम् रात्रिम् रात्रिम् वसति वसति साक्षात् साक्षादेव साक्षादिति साक्षात् एव संवत्सरम् संवत्सरमारभ्य संवत्सरमिति संवत्सरम् आरभ्य दीक्षन्ते आरभ्येत्यारभ्य दीक्षन्तार्तम् आर्तम् वै वा एते एते संवत्सरस्य संवत्सरस्याभि संवत्सरस्येति संवत्सरस्य अभिदीक्षन्ते दीक्षन्ते ये एकाष्टकायाम् एकाष्टकायाम् दीक्षन्ते एकाष्टकायामित्येकाष्टकायाम् दीक्षन्तेऽन्तनामानौ अन्तनामानावृतौ अन्तनामानावित्यन्तनामानौ ऋतो भवतः ऋतो यत्रितो भवतो व्यस्तम् व्यस्तम् वै व्यस्तमिति वीरस्तम् वा एते एते संवत्सरस्य संवत्सरस्याभि संवत्सरस्येति संवत्सरस्य अभिदीक्षन्ते दीक्षन्ते ये यदेकाष्टकायाम् एकाष्टकायामित्येक्षन्ते एताष्टकायामित्येकाष्टकायाम् दीक्षन्तेऽन्तनामानौ अन्तनामानावृतो अन्तनामानाविच्यन्तनामानौ ऋतो भवतः ऋतो यद्यतो भवतः फल्गुणे पूर्णमासे फल्गुणे पूर्णमासे दीक्षेरन् फल्गुणी पूर्णमासे फल्गुणी पूर्णमासे दीक्षेरन्मुखम् मुखम् वै वा एतत् एतत्संवत्सरस्य संवत्सरस्य यत् संवत्सरस्येति संवत्सरस्य यत्फल्गुणे पूर्णमासः फल्गुणे पूर्णमासो मुखतः फल्गुणे पूर्णमास इति फल्गुणी पूर्णमासः मुखत एव एव संवत्सरम् संवत्सरमारभ्य संवत्सरमिति संवत्सरम् आरभ्य दीक्षन्ते आरभ्येत्यारभ्य दीक्षन्ते तस्य तस्यैका एकैव एव निर्या निर्यायत् निर्येति निहीया यत्साम्मेघ्ये साम्मेघ्ये विशोवान् साम्मेघ्ये साम्मेघ्ये विशोवान् सम्पद्यते
विशोभानिति विशोभान् सम्पद्यते चित्रापूर्णमासे सम्पद्यत इति सम्पद्यते चित्रापूर्णमासे दीक्षेरन् चित्रापूर्णमास इति चित्रापूर्णमासे दीक्षेरन् मुखम् मुखम् वै वा एतत् एतत्संवत्सरस्य संवत्सरस्येत् संवत्सरस्येति संवत्सरस्य यच्चित्रापूर्णमासः चित्रापूर्णमासो मुखदः चित्रापूर्णमास इति चित्रापूर्णमासः मुखद एव संवत्सरम् संवत्सरमारभ्य संवत्सरमिति संवत्सरम् आरभ्य दीक्षन्ते आरभ्येत्यारभ्य दीक्षन्ते तस्य न काचन चन निर्या भवति निर्येति निहीया भवति चतुरहे पुरस्तात् चतुरः इति चतुर्होहे पुरस्तात् पौर्णमास्यै पौर्णमास्यै दीक्षेरन् पौर्णमास्या इति पौर्णमास्यै दीक्षेरन् तेषाम् एषामेकाष्टकायाम् एकाष्टकायाम् क्रयः एकाष्टकायामित्येकाष्टकायाम् क्रयः सम्पद्यते पद्यते तेन तेनैकाष्टकाम् एकाष्टकान्न एकाष्टकामित्येकाष्टकाम् न छम्बट् छम्बट् कुर्वन्ति तेषाम् एषाम् पूर्वपक्षे सुत्या पूर्वपक्षे इति पूर्वपक्षे सुत्या सम्पद्यते पद्यते पूर्वपक्षम् मासाः पूर्वपक्षमिति पूर्वापक्षम् मासा अभिसम्पद्यन्ते पद्यन्ते ते पूर्वपक्षे पूर्वपक्षौत् पूर्वपक्ष इति पूर्वापक्षे उत्तिष्ठन्ति तिष्ठन्ति तान् तानुत्तिष्ठतः उत्तिष्ठत ओषधयः उत्तिष्ठत इत्युदतिष्ठतः ओषधयो वनस्पतयः वनस्पतयो नो अनोत् उत्तिष्ठन्ति तिष्ठन्ति तान् तान् कल्याणी कल्याणी कीर्तिः कीर्तिरनो अनोत् उत्तिष्ठति तिष्ठत्यरात्सुः अरात्सु इमे यजमानाः यजमाना इति तत् तदनु अनुसर्वे राध्नुवन्ति राध्नुवन्ति इति राध्नुवन्ति स्वर्गम् वै स्वर्गमिति सुभागम् वा एते लोकम् लोकम् यन्ति ये सत्रमुपयन्ति उपयन्त्यभिन्ते अभीन्धते इन्धदेव एव दीक्षाभिः दीक्षाभिरात्मानम् आत्मानग्रश्रपयन्ते श्रपयन्त उपसद्भिः उपसद्भिर्द्वाभ्याम् उपसद्भिरित्युपसद्भिः द्वाभ्याम् लोमाव अपद्यन्ते यन्ति द्वाभ्याम् द्वाभ्याम् तुजम् तुजम् द्वाभ्याम् द्वाभ्यामसृत् असृद्वाभ्याम् द्वाभ्याम् मागुंसम् मागुंसम् द्वाभ्याम् द्वाभ्यामस्ति अस्ति द्वाभ्याम् द्वाभ्याम् मज्जानम् मज्जानमात्मदक्षिणम् आत्मदक्षिणम् वै आत्मदक्षिणमित्यात्मादक्षिणम् वै सत्रमात्मानम् आत्मानमेव एव दक्षिणाम् दक्षिणाम् नीत्वा सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकम् यन्ति यन्ति शिखाम् शिखामनो अनुप्रवपन्ते उपन्तरुध्यै रुध्या अथो रघीयागुंसः अथो इत्यथो रघीयागुंसः सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकमयाम अयामेति इतीति ब्रह्मवादिनो वदन्ति ब्रह्मवादिनेति ब्रह्मवादिनः अदन्त्यतिरात्रः अतिरात्रः परमः अतिरात्र इत्यतिरात्रः परमो यज्ञक्रतूणाम् यज्ञक्रतूणाम् कस्मात् यज्ञक्रतूणामिति यज्ञक्रतूणाम् कस्मात् तम् प्रथममुर उपयन्ति यन्तीति इत्येतत् एतद्वै वा अग्निष्टोमम् अग्निष्टोमम् प्रथमम् अग्निष्टोममित्यग्निस्तोमम् प्रथममुर उपयन्ति यञ्जथ अथोक्थ्यम् उक्थ्यमथ अथ षोडशिनम् षोडशिनमथ अथातिरात्रम् अतिरात्रमनुपूर्वम् अतिरात्रमित्यतिरात्रम् अनुपूर्वमेव अनुपूर्वमित्यनुपूर्वम् एवैतत् एतद्यज्ञक्रतून् यज्ञक्रतोनुपेत्य यज्ञक्रतोनिति यज्ञाकृतोन् उपेत्यतान् उपेत्येत्युपाहित्य तानालभ्य आलभ्य परिगृह्य आलभ्येत्यालभ्य परिगृह्य सोमम् परिगृह्येति परिगृह्य सोममेव एवैतत् एतत्पिबन्धः पिबन्धः आसते ज्योतिष्टोमम् ज्योतिष्टोमम् प्रथमम् ज्योतिष्टोममिति ज्योतिः स्तोमम् प्रथममुप उपयन्ते यन्ति ज्योतिष्टोमः ज्योतिष्टोमो वै ज्योतिष्टोम इति ज्योतिः स्तोमः वै स्तोमानाम् मुखम् मुखत एव स्तोमान् स्तोमान् प्रयुञ्जते युञ्जते ते सर्गस्तुताः सर्गस्तुता विराजम् सर्गस्तुता इसंस्तुताः विराजमभि विराजमिति विराजम् अभिसम् सम्पद्यन्ते पद्यन्ते द्वे च द्वे इति द्वे चर्चौः रचावति अतिरिच्येते रिच्येते एकया रिच्येते इति रिच्येते एकया गौः गौरतिरिक्तः
अतिरिक्त एकया अतिरिक्त इत्यतिरिक्तः एकयायुः आयुरूणः ऊणः सुवर्गः सुवर्गो वै सुवर्ग इति सुवहागः वै लोकः लोको ज्योतिः ज्योतिरूर्ग् ऊर्ग्विराट् विराट् सुवर्गम् विराडिति विराट् सुवर्गमेव सुवर्गमिति सुवहागम् एव तेन लोकम् लोकम् यन्ति यन्ति रसन्तरम् रसन्तरम् दिवाः रसन्तरमिति रसन्तरम् दिवा भवति भवति रसन्तरम् रसन्तरम् नक्तम् रसन्तरमिति रसन्तरम् नक्तमिति इत्याहुः आहुर्ब्रह्मवादिनः ब्रह्मवादिनः केन ब्रह्मवादिन इति ब्रह्मवादिनः केन तत् तदजामि अजामीति इति सौभरम् सौभरम् तृतीयसवने तृतीयसवने ब्रह्मसामम् तृतीयसवन इति तृतीयसवने ब्रह्मसामम् बृहत् ब्रह्मसाममिति ब्रह्मसामम् बृहत्तत् तन्मध्यतः मध्यतो दधति दधति विधृत्यै विधृत्यै तेन विधृत्या इति विधृत्यै तेनाजामि अजामीत्यजामि ज्योतिष्टोमम् प्रथमम् ज्योतिष्टोममिति ज्योतिः सोमम् प्रथमम् वा उपयन्ति यन्त्यस्मिन् अस्मिन्नेव एव तेन तेन लोके लोके प्रति प्रतिष्ठन्ति तिष्ठन्ति गोष्टोमम् गोष्टोमम् द्वितीयम् गोष्टोममिति गो सोमम् द्वितीयमुप उपयन्ति यन्त्यन्तरिक्षे अन्तरिक्ष एव तेन तेन प्रति प्रतिष्ठन्ति तिष्ठन्त्यायुष्टोमम् आयुष्टोमम् तृतीयम् आयुष्टोममित्यायुः स्तोमम् तृतीयमुप उपयन्ति यन्त्यमस्मिन् अमस्मिन्नेव एव तेन तेन लोके लोके प्रति प्रतिष्ठन्ति तिष्ठन्तीयम् इयम् वावज्योतिः ज्योतिरन्तरिक्षम् अन्तरिक्षम् गौः गौरसौ असावायुः आयुर्यत् यदेतान् एतान् सोमान् सोमानुपयन्ति उपयन्त्येषु उपयन्तीत्युपायन्ति येष्वेव एव तत् तल्लोकेषु लोकेषु सत्रिणः सत्रिणः प्रतिष्ठन्तः प्रतिष्ठन्तोयन्ति प्रतिष्ठन्त इति प्रतिष्ठन्तः यन्ति ते ते सर्गस्तुताः सर्गस्तुता विराजम् सर्गस्तुता इति संस्तुताः विराजमभि विराजमिति विराजम् अभिसम् सम्पद्यन्ते पद्यन्ते द्वे द्वे च द्वे इति द्वे चर्चौ रिचावति अतिरिच्येते रिच्येते एकया रिच्येते इति रिच्येते एकया गौः गौरतिरिक्तः अतिरिक्त एकया अतिरिक्त इत्यतिरिक्तः एकयायुः आयुरूणः ऊणः सुवर्गः सुवर्गो वै सुवर्ग इति सुवहागः वै लोकः लोको ज्योतिः ज्योतिरोर्ग् ओर्ग्विराट् विराडूर्जम् विराडिति विराट् ऊर्जमेव एवाव अवरुन्धते रुन्धते ते तेन न क्षुधा क्षुधार्तिम् आर्तिमा आर्चन्ति रक्षन्त्यक्षोधुकाः अक्षोधुका भवन्ति भवन्ति क्षुत्सम्बाधाः क्षुत्सम्बाधा इव क्षुत्सम्बाधा इति क्षुत्सम्बाधाः इव हि सत्रिणः सत्रिणो अग्निष्टोमौ अग्निष्टोमाभिधः अग्निष्टोमा विद्यग्ने स्तोमौ अभिधः प्रथी प्रथीतौ प्रथी इति प्राधी ता उक्त्याः उक्त्या मध्ये मध्ये नभ्यम् नभ्यम् तत् तत्तत् तदेतत् एतत्पर्यत् पर्यद्देवचक्रम् पर्यदिति परीयत् देवचक्रम् यत् देवचक्रमिति देवचक्रम् यदेतेन एतेन षडहेन षडहेन यन्ति षडहेनेति षड् अहेन यन्ति देवचक्रम् देवचक्रमेव देवचक्रमिति देवचक्रम् एव समारोहन्ति समारोहन्तिरिष्ट्यै समारोहन्तेति सम् आरोहन्ति अरिष्ट्यैते ते स्वस्ति स्वस्ति सम् समश्नुमते अश्नुमते षडहेन षडहेन यन्ति षडहेनेति षड् अहेन यन्ति षड् षड्वै वा ऋतवः ऋतव ऋतुषु ऋतुष्वेव एव प्रति प्रतिष्ठन्ति तिष्ठन्त्युभयतोः ज्योतिषा उभयतोः ज्योतिषायन्ति उभयतोः ज्योतिषेत्युभयतः ज्योतिषाः यन्त्युभयतः उभयत एव सुवर्गे सुवर्गे लोके सुवर्ग इति सुवहागे लोके प्रतिष्ठन्तः प्रतिष्ठन्तोयन्ति प्रतिष्ठन्त इति प्रतिष्ठन्तः यन्ति द्वौ द्वौ षडहौ षडहौ भवतः षडः विधि षड् अहौ भवतस्तानि तानि द्वादश द्वादशाहानि अहानि सम्पद्यन्ते पद्यन्ते द्वादशः द्वादशो वै पुरुषः पुरुषो द्वे द्वे सख्यौः द्वे इति द्वे सख्यौ द्वौ द्वौ बाहू बाहू आत्मा बाहू इति बाहू आत्मा च शिरः शिरश्च चत्वारि चत्वार्यङ्गानि अङ्गानि स्तनौः स्तनौ द्वादशौ द्वादशौ तत् तत्पुरुषम् पुरुषमनु अनुपर्यावर्तन्ते पर्यावर्तन्ते त्रयः पर्यावर्तन्त इति परि आवर्तन्ते त्रयः षडहाः षडः भवन्ति षडः इति षडहाः भवन्ति तानि तान्यष्टादश
अष्टादशाहानि अष्टादशेत्यष्टादश अहानि सम्पद्यन्ते पद्यन्ते नवान्यानि अन्यानि नवान्यानि अन्यानि नव वै पुरुषे प्राणाः प्राणास्तत् प्राणादि प्राणाः तत्प्राणान् प्राणाननु प्राणानिति प्राणान् अनु पर्यावर्तन्ते चत्वारः पर्यावर्तन्त इति परि आवर्तन्ते चत्वारः षडहाः षडः भवन्ति षडः इति षडहाः भवन्ति तानि चतुर्विंशतिः चतुर्विंशतिरहानि चतुर्विंशतिरिति चतुः विंशतिः अहानि सम्पद्यन्ते पद्यन्ते चतुर्विंशतिः चतुर्विंशतिरर्धमासाः चतुर्विंशतिरिति चतुः विंशतिः अर्धमासाः संवत्सरः अर्धमासा इत्यर्धमासाः संवत्सरस्तत् संवत्सर इति संवत्सरः तत्संवत्सरम् संवत्सरनु संवत्सरमिति संवत्सरम् अनुपर्यावर्तन्ते पर्यावर्तन्ते प्रतिष्ठितः पर्यावर्तन्त इति परि आवर्तन्ते अप्रतिष्ठितः संवत्सरः अप्रतिष्ठित इत्यप्रतिष्ठितः संवत्सर इति संवत्सर इति संवत्सरः इति खलु खलु वै वा आहो आहुर्वर्षीयान् वर्षीयान् प्रतिष्ठायाः प्रतिष्ठाया इति प्रतिष्ठाया इति प्रतिष्ठायाः इत्येतावत् एतावद्वै वै संवत्सरस्य ब्राह्मणम् संवत्सरस्येति संवत्सरस्य ब्राह्मणम् यावत् यावन्मासः मासो मासि मासि मासिमाहस्येव मासि मासीति मासि मासि एव प्रतिष्ठन्तः प्रतिष्ठन्तो यन्ते प्रतिष्ठन्त इति प्रतिष्ठन्तः यन्तेति यन्ते मेषस्त्वाः त्वा पचतैः पचतैरवतु भवतु लोहितग्रीवः लोहितग्रीवश्छागैः लोहितग्रीव इति लोहितग्रीवः छागैः शल्मलिः शल्मलिर्वृद्ध्याः वृद्ध्या वर्णः वर्णो ब्रह्मणा ब्रह्मणा प्लक्षः प्लक्षो मेधेन मेधेनन्यग्रोधः न्यग्रोधश्च मसैः चमसैरुदुम्बरः उदुम्बर ऊर्जा ऊर्जा गायत्री गायत्री छन्दोभिः छन्दोभिस्त्रिवृत् छन्दोभिरिति छन्दःभिः त्रिवृत्स्तोमैः त्रिवृदिति त्रिवृत् स्तोमैरवन्देः अवन्देस्थ स्थावन्देः अवन्देस्त्वा त्वावन्तु अवन्तु प्रियम् प्रियम् त्वा प्रियाणाम् प्रियाणाम् वरिशिष्ठम् वरिशिष्ठमाप्यानाम् आप्यानाम् निधीनाम् निधीनाम् त्वा निधीनामिति निधीना त्वा निधिपतिम् निधिपतिम् हवामहे निधिपतिमिति निधिपतिम् हवामहे वसो वसो मम वसो इति वसो ममेति मम कूप्याभ्यः स्वाहा स्वाहा कूल्याभ्यः कूल्याभ्यः स्वाहा स्वाहा विकर्याभ्यः विकर्याभ्यः स्वाहा विकर्याभ्येति विकर्याभ्यः स्वाहा वृट्याभ्यः अवट्याभ्यः स्वाहा स्वाहा खन्याभ्यः खन्याभ्यः स्वाहा स्वाहा ह्रद्याभ्यः ह्रद्याभ्यः स्वाहा स्वाहा सूद्याभ्यः सूद्याभ्यः स्वाहा स्वाहा सरस्याभ्यः सरस्याभ्यः स्वाहा स्वाहा वैषन्देभ्यः वैषन्देभ्यः स्वाहा स्वाहा पल्वल्याभ्यः पल्वल्याभ्यः स्वाहा स्वाहा वर्ष्याभ्यः वर्ष्याभ्यः स्वाहा स्वाहा वर्ष्याभ्यः वर्षाभ्यः स्वाहा स्वाहा ह्रादुनीभ्यः ह्रादुनीभ्यः स्वाहा ह्रादुनीभ्यैति ह्रादुनीभ्यः स्वाहा पृष्वाभ्यः पृष्वाभ्यः स्वाहा स्वाहा स्यन्दमानाभ्यः स्यन्दमानाभ्यः स्वाहा स्वाहा स्थावराभ्यः स्थावराभ्यः स्वाहा स्वाहा नादेयीभ्यः नादेयीभ्यः स्वाहा स्वाहा सैन्धवेभ्यः सैन्धवेभ्यः स्वाहा स्वाहा समुद्र्याभ्यः समुद्र्याभ्यः स्वाहा स्वाहा सर्वाभ्यः सर्वाभ्यः स्वाहा स्वाहेति स्वाहा अभ्यः स्वाहा अभ्ययतिरेभ्यः स्वाहा वहन्देभ्यः वहन्देभ्यः स्वाहा स्वाहा परिवहन्देभ्यः परिवहन्देभ्यः स्वाहा परिवहन्देभ्येति परिवहन्देभ्यः स्वाहा समन्दम् समन्दम् वहन्तेभ्यः समन्दमिति सम्मन्दम् वहन्तेभ्यः स्वाहा स्वाहा शीघ्रम् शीघ्रम् वहन्तेभ्यः वहन्तेभ्यः स्वाहा स्वाहा शीभम् शीभम् वहन्तेभ्यः वहन्तेभ्यः स्वाहा स्वाहोग्रम् उग्रम् वहन्तेभ्यः वहन्तेभ्यः स्वाहा स्वाहा भीमम् भीमम् वहन्तेभ्यः वहन्तेभ्यः स्वाहा स्वाहाम्भोभ्यः अम्भोभ्यः स्वाहा अम्भोभ्य इत्यम्भाभ्यः स्वाहा नभोभ्यः नभोभ्यः स्वाहा नभोभ्यति नभाभ्यः स्वाहा महोभ्यः महोभ्यः स्वाहा महोभ्येति महाभ्यः स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा यो अर्वन्दम् अर्वन्दम् जिघागुंसति जिघागुंसति तम् तमभि अभ्यमीति अमीति वरुणः
वरुण इति वरुणः, परो मर्तः, मर्तः परः, परश्वा श्वेतिश्वा, अहम् च त्वम् त्वम् च वृत्रहन् वृत्रहान् सम् वृत्रहन्निति वृत्रहन् सम् बभूव बभूव सनिभ्यः सनिभ्यः सनिभ्यैः सनिभ्यः एत्या अरातीवाचित् चिदद्रिवः अद्रिवो नो अद्रिवैत्यद्रीवः अनुनौ नौ शूर शूरमगुंसतैः मगुंसतैः भद्राः भद्रा इन्द्रस्य इन्द्रस्य रातयः रातय इति रातयः अभिक्रत्वा क्रत्वेन्द्र इन्द्रभूः भूरथ अधर्जुमन् जुमन्न न ते ते विव्यग् विव्यङ्महिमानम् महिमानगम् रजागुंसि रजागुंसीति रजागुंसि स्वेनाहि हि वृत्रम् वृत्रकम् शवसा शवसा जघन्थ जघन्थन न शत्रुः शत्रुरन्तम् अन्तम् विविदत् विविदद्युधा युधाते तैरिते नमो राज्ञे राज्ञे नमः नमो वरुणाय वरुणाय नमः नमोऽश्वाय अश्वाय नमः नमः प्रजापतये प्रजापतये नमः प्रजापतय इति प्रजापतये नमोऽधिपतये अधिपतयेऽधिपतिः अधिपतय इत्यधिपतये अधिपतिरसि अधिपतिरित्यधिपतिः अस्यधिपतिम् अधिपतिम् मा अधिपतिमित्यधिपतिम् मा कुरु कुर्वधिपतिः अधिपतिरहम् अधिपतिरित्यधिपतिः अहम् प्रजानाम् प्रजानाम् भूयासम् प्रजानामिति प्राजानाम् भूयासम् माम् माम् धेहि धेहि मयि मयि धेहि धेह्युपाकृताय उपाकृताय स्वाहा उपाकृतायेत्युपाकृताय स्वाहा लब्धाय आलब्धाय स्वाहा आलब्धायेत्यालब्धाय स्वाहा हृताय हृताय स्वाहा स्वाहेति स्वाहा मयोभूर्वातः मयोभूरिति मयः भूः वातो अभि अभिवातु वातूस्राः उस्रा ऊर्जस्वतीः ऊर्जस्वतीरोषधीः ओषधीरा आरिषन्ताम् रिषन्तामिति रिषन्ताम् पीबस्वती जीवधन्याः जीवधन्याः पिबन्तु जीवधन्या इति जीवाधन्याः पिबन्तु अवसाय अवसाय पद्वते पद्वते रुद्र पद्वत इति पद्वते रुद्रमृड मृडेति मृड याः सरूपाः सरूपा विरूपाः सरूपा इति सारूपाः विरूपा एकरूपाः विरूपा इति विरूपाः एकरूपा यासाम् एकरूपा इत्येकरूपाः यासामग्निः अग्निरिष्ट्या इष्ट्या नामानि नामानि वेद वेदेति वेद या अङ्गिरसः अङ्गिरसस्तपसा तपसेह इह चक्रुः चक्रुस्ताभ्यः ताभ्यः पर्जन्य पर्जन्यमहि महि शर्म शर्म यच्छ यच्छेति यच्छ या देवेषु देवेषु तनुवम् तनुवमैरयन्त ऐरयन्त यासाम् यासागुम् सोमः सोमो विश्वाः विश्वारूपाणि रूपाणि वेद वेदेति वेद ता अस्मभ्यम् अस्मभ्यम् वयसा अस्मभ्यमित्यस्माभ्यम् वयसा पिन्वमानाः पिन्वमानाः प्रजापतीः प्रजापतीरिन्द्र प्रजापतीरिति प्रजापतिः इन्द्रगोष्ठे गोष्ठे रिरीः गोष्ठेति गोष्ठे रिरीहीति रिरीः प्रजापतिर्मह्यम् प्रजापतिरिति प्रजापतिः मह्यमेताः एतारराणः रराणो विश्वैः विश्वैर्देवैः देवैः पितृभिः पितृभिः संविधानः पितृभिरिति पितृभिः संविधान इति संविधानः शिवाः सतीः सतीरुप उपनः नो गोष्ठम् गोष्ठमा गोष्ठमिति गोस्थम् आकः अकस्तासाम् तासाम् वयम् अयम् प्रजया प्रजयासम् प्रजयेति प्राजया सगुम् सदेम सदेमेति सदेम इह धृतिः धृति स्वाहा स्वाहेह इह विधृतिः विधृति स्वाहा विधृतिरिविधृतिः स्वाहेह इह रन्दिः रन्दि स्वाहा स्वाहेह इह रमतिः रमति स्वाहा स्वाहा मही महीमो ऊषु सुसूत्रामाणम् सूत्रामाणमिति सूत्रामाणम् किग्रस्वित् सिदासीत् आसीत् पूर्वचित्तिः पूर्वचित्तिः किम् पूर्वचित्तिरिति पूर्वाचित्तिः किग्रस्वित् सिदासीत् आसीत् बृहत् बृहद्वयः वय इति वयः किग्रस्वित् सिदासीत् आसीत् विषङ्गिला विषङ्गिला किम् किग्रस्वित् सिदासीत् आसीत् पिलिप्पिला पिलिप्पिलेति पिलिप्पिला यौरासीत् आसीत् पूर्वचित्तिः पूर्वचित्तिरश्वः पूर्वचित्तिरिति पूर्वाचित्तिः अश्व आसीत् आसीत् बृहत् बृहद्वयः वय इति वयः रात्रिरासीत् आसीत् विषङ्गिला विषङ्गिलाभिः अभिरासीत् आसीत् पिलिप्पिला पिलिप्पिलेति पिलिप्पिला तस्वित् श्रिदेकाकी एकाकी चलति चलति कः कवो उस्वित् स्विज्जायते जायते पुनः पुनरिति पुनः किग्रस्वित् सिद्धिमस्य हिमस्य भेषजम्
भेषजम् किम् किघ्स्वित् स्विदावपनम् आवपनम् महत् आवपनमित्यावपनम् महदिति महत् सूर्य एकाकी एकाकी चरति चरति चन्द्रमाः चन्द्रमा जायते जायते पुनः पुनरिति पुनः अग्निर्हिमस्य हिमस्य भेषजम् भेषजम् भूमिः भूमिरावपनम् आवपनम् महत् आवपनमित्यावपनम् महदिति महत् पृच्छामि त्वा त्वापरम् परमन्दम् अन्दम् पृथिव्याः पृथिव्याः पृच्छामि पृच्छामि त्वा त्वा भुवनस्य भुवनस्य नाभिम् नाभिमिति नाभिम् पृच्छामि त्वा त्वा वृष्णः वृष्णो अश्वस्य अश्वस्य वेदः वेदः पृच्छामि पृच्छामि वाचः वाचः परमम् परमम् व्योम व्योमे दिवि ओम वेदिमाहुः आहुः परम् परमन्दम् अन्दम् पृथिव्याः पृथिव्या यज्ञम् यज्ञमाहुः आहुर्भुवनस्य भुवनस्य नाभिम् नाभिमिति नाभिम् सोममाहुः आहुर्वृष्णः वृष्णो अश्वस्य अश्वस्य रेदः रेदो ब्रह्म ब्रह्मैव एव वाचः वाचः परमम् परमम् व्योम व्योमे दिवि ओम अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमा मानयति नयति कः कश्चन शनेति जन सस्यश्वकः अश्वक इत्यश्वकः सुभगे काम्पीलवासिनि सुभग इति सुभगे काम्पीलवासिनि सुवर्गे काम्पीलवासिनीति काम्पीलावासिनि सुवर्गे लोके सुवर्ग इति सुभागे लोके सम् सम्र प्रोर्ण्वाथाम् ऊर्ण्वाथामित्यूर्ण्वाथाम् आहम् अहमजानि अजानि गर्भथम् गर्भथमा गर्भथमिति गर्भाथम् आ त्वम् त्वमजासि अजासि गर्भथम् गर्भथमिति गर्भाथम् तौ सः सः चतुरः चतुरः पदः पदः सम् सम्र प्रसारयावहि सारयावहा इति सारयावहि वृषावाम् वागुम् रेतोधाः रेतोधा रेतः रेतोधा इति रेतः धाः रेतो दधातु दधातूत् उत्सख्योः सख्योर्घृतम् घृतम् धेहि देह्यञ्जिम् अञ्जिमुदञ्जिम् उदञ्जिमनु उदञ्जिमित्युदञ्जिम् अन्वज अजेत्यज यस्त्रीणाम् स्त्रीणाम् जीवभोजनः जीवभोजनो यः जीवभोजन इति जीवभोजनः यासाम् आसाम् बिलधावनः बिलधावन इति बिलधावनः प्रियस्त्रीणाम् स्त्रीणामवीच्यः अवीच्य इत्यवीच्यः यासाम् आसाम् कृष्णे कृष्णे लक्ष्मणि लक्ष्मणि सर्दिकृतिम् सर्दिकृतिम् परावधीत् परावधीदिति परावधीत् अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमः मायभति यभगिकः कश्चन चनेति जन सदस्यश्वकः अश्वक इत्यश्वकः ऊर्ध्वामेना एनामुत् उच्छ्रयतात् श्रयतात् वेणुभारम् वेणुभारम् गिरौ वेणुभारमिति वेणुभारम् गिराविव इवेतीव अथास्याः अस्या मध्यम् मध्यमेधता एधतागुम् शीते शीते वाते वाते पुनन् पुनन्निव इवेतीव अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमा मायभति अभदिकः कश्चन चनेति जन सस्यश्वकः अश्वक इत्यश्वकः यद्धरिणी हरिणीयवम् यवमद्दि अद्दिन न पुष्टम् पुष्टम् पशु पशुमन्यते मन्यत इति मन्यते शूद्रायत् यदर्यजारा अर्यजारा न अर्यजारेऽद्यर्याजारा न पोषाय ओषाय धनायति धनायतीति धनायति अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमाः मायभति यभदिकः कश्चन चनेति जन सस्यश्वकः अश्वक इत्यश्वकः इयञ्जका यका शकुन्तिका शकुन्तिकाहलम् आहलमिति आहलमित्याहलम् इति सर्पति सर्पदिति सर्पति आहलम् गभे आहतमित्याहलम् गभे वसः पसोनि निजल्गुलीति जल्गुलीति धाणिका धाणिकेति धाणिका अम्बे अम्बालि अम्बाल्यम्बिके अम्बिकेन नमाः मायभति व्यभदिकः कश्चन चनेति जन सदस्यश्वकः अश्वक इत्यश्वकः माता च शते ते पिता पिता च शते एग्रम् अग्रम् वृक्षस्य वृक्षस्य रोहतः रोहत इति रोहतः प्रसुलामि सुलामीति इति ते ते पिता पिता गभे गभे मुष्टिम् मुष्टिमदगुंसेद् अतगुंसेदित्यतगुंसेद् अधिक्रावण्णो अकारिषम् अधिक्रावण्ण इतिधिक्रावण्णः अकारिषम् जिष्णोः जिष्णोऽश्वस्य अश्वस्य वाजिनः वाजिन इति वाजिनः सुरभिनः द्वामुखाः मुखाः करत् करदित्र प्रणः न आयोगुंषि आयोगुंषि तारिषत् तारिषदिति तारिषत् आपोहि हेष्ठ स्थामयो भुवः अयोभुवस्ताः अयोभुव इति मयः भुवः
तानः न ऊर्जे ऊर्जे दधातन दधातनेति दधातन महेरणाय रणाय चक्षसे चक्षस इति चक्षसे यो वः शिवतमः शिवतमो रसः शिवतम इति शिवातमः रसस्तस्य तस्य भाजयत भाजयतेह इह नः न इति नः उशतीरिव इव मातरः मातर इति मातरः तस्मारम् अरङ्गमाम दमामवः भोजस्य यस्य क्षयाय क्षयाय जिन्वथ जिन्वथेति जिन्वथ आपो जनयथ जनयथा च नः न इति नः भूर्भुवः भुवः सुवः सुवर्वसवः वसवस्त्वा त्वाञ्जन्तु अञ्जन्तु गायत्रेण आयत्रेण छन्दसा छन्दसा रुद्राः रुद्रास्त्वा त्वाञ्जन्तु अञ्जन्तु त्रैष्टुभेन त्रैष्टुभेन छन्दसा छन्दसादित्याः आदित्यास्त्वा त्वाञ्जन्तु अञ्जन्तु जागतेन जागतेन छन्दसा छन्दसा यत् यद्वातः वातो अपः अपो अगमद् अगमदिन्द्रस्य इन्द्रस्य तनुवम् तनुवम् प्रियाम् प्रियामिति प्रियाम् एतद्यस्तोतः स्तोतरेतेन एतेन प्रथा अथा पुनः पुनरश्वम् अश्वमा आवर्तयासि वर्तयासि नः न इति नः शाची यशः यशो मम मम इति मम यव्यायी यव्यायी गव्याया एतद् एतद्देवाः देवान्नम् अन्नमत्त अत्तैतत् एतदन्नम् अन्नमद्धि अन्धि प्रजापतेः प्रजापत इति प्रजापतेः युञ्जन्ति ब्रध्नम् ब्रध्नमरुषम् अरुषम् चरन्तम् चरन्तम् परि परितस्थुषः तस्थुष इति तस्थुषः रोचन्ते रोचना रोचना दिवि दिवीति दिवि युञ्जन्त्यस्य अस्य काम्या काम्या हरी हरी विवक्षसा हरी इति हरी विवक्षसा रथे विपक्षसे दिवीपक्षसा रथ इति रथे श्रोणाधृष्णो धृष्णो निर्वाहस धृष्णो इति धृष्णो निर्वाहसेति निर्वाहस केतुम् कृण्वन् कृण्वन्न केतवे अकेतवे पेशः पेशो मर्याः मर्यापेशसे अपेशस इत्यपेशसे समुषद्भिः उषद्भिरजायथाः उषद्भिरित्युषद्भिः अजायथा इत्यजायथाः प्राणाय स्वाहा प्राणायेति प्राणाय स्वाहा व्यानाय व्यानाय स्वाहा व्यानायेति वीहनाय स्वाहा पानाय अपानाय स्वाहा अपानायेत्यपानाय स्वाहा स्नावभ्यः स्नावभ्य स्वाहा स्नावभ्यैति स्नावाभ्यः स्वाहा सन्तानेभ्यः सन्तानेभ्य स्वाहा सन्तानेभ्यैति सन्तानेभ्यः स्वाहा परिसन्तानेभ्यः परिसन्तानेभ्यः स्वाहा परिसन्तानेभ्यैति परिसन्तानेभ्यः स्वाहा पर्वभ्यः पर्वभ्यः स्वाहा पर्वभ्यैति पर्वाभ्यः स्वाहा सन्धानेभ्यः सन्धानेभ्यः स्वाहा सन्धानेभ्यैति सन्धानेभ्यः स्वाहा शरीरेभ्यः शरीरेभ्यः स्वाहा स्वाहा यज्ञाय यज्ञाय स्वाहा स्वाहा दक्षिणाभ्यः दक्षिणाभ्यः स्वाहा स्वाहा स्वर्गाय स्वर्गाय स्वाहा स्वर्गायेति स्वभागाय स्वाहा लोकाय लोकाय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा सिताय स्वाहा स्वाहा सिताय असिताय स्वाहा स्वाहाभिहिताय अभिहिताय स्वाहा अभिहितायेत्यभिहिताय स्वाहानभिहिताय अनभिहिताय स्वाहा अनभिहितायेत्यनभिहिताय स्वाहायुक्ताय युक्ताय स्वाहा स्वाहायुक्ताय अयुक्ताय स्वाहा स्वाहा सुयुक्ताय सुयुक्ताय स्वाहा सुयुक्तायेति सोयुक्ताय स्वाहोद्युक्ताय उद्युक्ताय स्वाहा उद्युक्तायेद्युदयुक्ताय स्वाहा विमुक्ताय विमुक्ताय स्वाहा विमुक्तायेति विमुक्ताय स्वाहा प्रमुक्ताय प्रमुक्ताय स्वाहा प्रमुक्तायेति प्रमुक्ताय स्वाहा वञ्चते वञ्चते स्वाहा स्वाहा परिवञ्चते परिवञ्चते स्वाहा परिवञ्चत इति परिवञ्चते स्वाहा संवञ्चते संवञ्चते स्वाहा संवञ्चत इति संवञ्चते स्वाहा अनुवञ्चते अनुवञ्चते स्वाहा अनुवञ्चत इत्युनुवञ्चते स्वाहोद्वञ्चते उद्वञ्चते स्वाहा उद्वञ्चत इत्युदवञ्चते स्वाहा यते यते स्वाहा स्वाहा धावते धावते स्वाहा स्वाहा तिष्ठते तिष्ठते स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा ॐ सप्तमकाण्डे चतुर्थः प्रश्नः समाप्तः